श्रीगणेशाय नमः। अथ श्रीयोगशान्तिप्रदं गणाधीशस्तोत्रम्। कर्दमोवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च। योगः शान्तिमयः सद्य प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम्। केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका।
तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते सा तिष्ठति शास्त्रसम्मतां ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तां गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते सा तिष्ठति शास्त्रसम्मतां ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तां गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः
त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकाम् तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतां ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकाम् तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतां ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै
देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम् केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिलोवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानदा सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने
य आदिः प्रलयान्ते सा तिष्ठति शास्त्रसम्मतां ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तां गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वै देहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तक्योर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश सचित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्वर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्राह्मणस्पतिः तस्मात् तं भज मन्त्रेणैकाक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदाम्।